श्रीगणेशाय नमः। ॐ नमः पराशक्त्यै। चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी। शोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्करपीडितारिरसनां भ्राम्यद्गदविभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते। देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुमन्त्री मनोज्ञाक्षरम् विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्। वादिमुक्तिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः। श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता चैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः। तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रामणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रशान्तप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव। नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भयशत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीताम्बरे शोभने मातः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम्। निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम्। श्रीगणेशाय नमः। ॐ नमः पराशक्त्यै। चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला
स्मरामि बगलामुखी विमुख सन्मनस्तंभिनी शोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्कर पीडितारिरसनां भ्राम्यद्गदविभ्रमः ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरम् विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात् वादिमुक्तिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता चैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रामणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रशान्तप्रदं सौभाग्यैकनिकेतनं मम दिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भय शत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीताम्बरे शोभने तत्पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णं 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 सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुख सन्मनस्तंभिनी
पीयूषोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्कर पीडितारिरसनां भ्राम्यद्गद विभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वा त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरम् विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात् वादिमुक्तिरं प्रति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता चैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रसादप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भय शत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने भक्तः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम् निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् श्रीगणेशाय नमः ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहत विपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी पीयूषोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्कर पीडितारिरसनां भ्राम्यद्गद विभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरम् विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्
प्रतिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता जैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः तन्नामग्रहणेन संसदि मुखस्तम्भो भवेद्वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रामणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रशान्तप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भयशत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने मातः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् श्रीगणेशाय नमः ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी शोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्करपीडितारिरसनां भ्राम्यद्गदविभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते देवि त्वच्चरणाम्बुजार्चनकृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरम् विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात् वादिमुप्रतिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता जैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः
प्रसादप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव। नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तं भयशत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने मातः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम्। निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम्। श्रीगणेशाय नमः। ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी। शोदति मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्करपीडितारिरसनां भ्राम्यद्गदविभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते। देवि त्वच्चरणाम्बुजार्चनकृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुमन्त्री मनोज्ञाक्षरम् विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्। वादिमूकतिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः। श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता जैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः। तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रसादप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव। नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तं भयशत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने मातः पाहि सदा कृपाणि
निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् श्रीगणेशाय नमः। ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी। शोदति मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्करपीडितारिरसनां भ्राम्यद्गदविभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते। देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुमन्त्री मनोज्ञाक्षरम् निष्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवम् तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्। वादिमुप्रतिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः। श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता चैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः। तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रसादप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव। नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भयशत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने मातः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम्। निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम्।
श्रीगणेशाय नमः। ॐ नमः पराशक्त्यै। चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी। शोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्करपीडितारिरसनां भ्राम्यद्गदविभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते। देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरं विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्। वादिमुक्तिरं क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः। श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता चैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः। तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रशान्तप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव। नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भय शत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने मातः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम्। निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम्। श्रीगणेशाय नमः। ॐ नमः पराशक्त्यै। चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला
स्मरामि बगलामुखी विमुख सन्मनस्तंभिनी शोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्कर पीडितारिरसनां भ्राम्यद्गदविभ्रमः ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरं विट्ठध्यानपरोऽथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात् वादिमुप्रतिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता जैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूतप्रेतपिशाच दुष्टग्रहं चित्तप्रशान्तप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भय शत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीताम्बरे शोभने तत्पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम् निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् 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 इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णम् श्रीगणेशाय नमः ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुख सन्मनस्तंभिनी
पीयूषोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्कर पीडितारिरसनां भ्राम्यद्गद विभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरम् ध्यानपरोथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात् वादिमुप्रतिरङ्कति क्षितिपतिर्वैश्वानरोषीपति क्रोधी शान्तति दुर्जनः सुजनति क्षिप्रानुगः भञ्जति गर्वी खर्वति सर्वविच्च जडति त्वं मन्त्रिणा यन्त्रितः श्रीनित्ये बगलामुखि प्रतिदिनं कल्याणि तुभ्यं नमः मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगता जैत्रं च चित्रं हिते माता श्रीबगलेति नाम ललितं यस्यास्ति जिह्वाग्रतः तन्नामग्रहणेन संसदि मुखस्तम्भो भवेत् वादिना दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूतप्रेतपिशाचदुष्टग्रहं चित्तप्रसादप्रदं सौभाग्यैकनिकेतनं मम त्रिशोकारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं बभूव नमस्ते बगलामुखि प्रतिदिनं भक्तस्य ते रक्षणं वाणीस्तम्भय शत्रुवर्गविषयां बुद्धिं विनाशं कुरु जीवां कीलय दुष्टचित्तनिचयं पीतां परे शोभने मातः पाहि सदा कृपाणि दशिने विश्वेश्वरि पाहि माम् निर्दलामुखि महाविद्ये सर्वशत्रुविनाशिनि भक्तानां वरदे देवी त्राहि मां शरणागतम् इति श्रीबगलामुखी स्तोत्रम् सम्पूर्णं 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 सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः ॐ नमः पराशक्त्यै चलत्कनककुण्डलोल्लसितचारुगण्डस्थली लसत्कनकचम्पकद्युतिमदिन्दुविशालानना गदाहतविपक्षका कलितलोलजिह्वाञ्चला स्मरामि बगलामुखी विमुखसन्मनस्तम्भिनी पीयूषोदधि मध्यचारुविलसद्रक्तोत्पले मण्डपे यत्सिंहासने मौलिपातितरिपुप्रेतासनाध्यासिनी स्वर्णाभाङ्कर पीडितारिरसनां भ्राम्यद्गद विभ्रमा ध्यायेद्यस्ति तस्य सहसा सद्यः सर्वापद क्षीयते देवि त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुं मन्त्री मनोज्ञाक्षरम् ध्यानपरोथ कुम्भकवशात् बीजं स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्
క్షితిరంకతి క్షితిపతిర్వైశ్వానరోషీపతి క్రోధీ శాంతతి దుర్జనः సుజనతి క్షిప్రానుగ భంజతి గర్వీ ఖర్వతి సర్వవిచ్చ జడతి త్వం మంత్రిణా యంత్రితః శ్రీనిత్యే బగలాముఖి ప్రతిదినం కళ్యాణి తుభ్యం నమః మంత్రస్తావదలం విపక్షదలనే స్తోత్రం పవిత్రం చ తే యంత్రం వాది నియంత్రణం త్రిజగతా జైత్రం చ చిత్రం హితే మాత శ్రీ బగలేతి నామ లలితం యస్యాస్తి జీవగ్రతః తన్నామగ్రహణేన సంసది ముఖస్తంభో భవేద్వాదినా దుష్టస్తంభనముగ్ర విఘ్నశమనం దారిద్ర్య విద్రావణం భూత ప్రేత పిశాచ దుష్టగ్రహం చిత్తప్రశాంతప్రదం సౌభాగ్యైకనికేతనం మమ త్రిశోకారుణ్యపూర్ణామృతం మృత్యోర్మారణమావిరస్తు పురతో మాతస్త్వదీయం బభూవ్ నమస్తే బగలాముఖి ప్రతిదినం భక్తస్య తే రక్షణం వాణీస్తంభయ శత్రువర్గ విషయాం బుద్ధిం వినాశం కురు జీవాం కీలయ దుష్ట చిత్త నిచయం పీతాంబరే శోభనే నాథః పాహి సదా కృపాణి దశినే విశ్వేశ్వరి పాహి మాం నిర్దలాముఖి మహావిద్యే సర్వశత్రు వినాశిని భక్తానాం వరదే దేవి త్రాహి మాం శరణాగతం ఇతి